ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। सर्वेषां महाजनानां सह कुटुम्बानां क्षेमस्थैर्यवीर्यविजयारोग्य ऐश्वर्याणामभिवृद्ध्यर्थं ललिता महात्रिपुरसुन्दरी परिपूर्णकटाक्षसिद्धिद्वारा चिन्तितमनोरथप्राप्त्यर्थं यथाशक्ति अष्टोत्तरशतनामार्चनम् अद्य करिष्ये। ध्यानम्। सुधासिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयाम् भजन्ति त्वाम् धन्याः कतिचन चिदानन्दलहरीम्। गतास्ते मञ्जत्वम् द्रुहिण हरिरुद्रेश्वरभृतः शिवस्वच्छाय घटितकपटप्रच्छदपटः त्वदीयानाम् भासाम् प्रतिफलनराका अरुणदया शरीरी शृङ्गारः रसैव दृशाम् दोग्धिकुतुकम्। अरालाकेशेषु प्रकृतिशरळा मन्दहसिते शिरीषाभाजिद्ये दृशतु बलशोभा कुचतटे वृषम् तन्वी मध्ये ऋतुः उरसि चारोगविषये तव त्रातुम् शम्भोः जयति करुणा काचिदरुणा। ॐ ऐं ह्रीं श्रीं रजताचलशृङ्गाग्रमध्यस्थायै नमो नमः। हिमाचलमहावंशपावनायै नमो नमः। शङ्करार्धाङ्गसौन्दर्यशरीरायै नमो नमः। लसन्मरगदस्वच्छ विग्रहायै नमो नमः। महातिशयसर्वाङ्गलावण्यायै नमो नमः। शशाङ्कशेखरप्राणवल्लभायै नमो नमः। सदा पञ्चदशात्मैकस्वरूपायै नमो नमः। वज्रमाणिक्यकटककिरीटायै नमो नमः। कस्तूरीतिलकोद्भासिनिटिलायै नमो नमः। भस्मरेखाङ्कितलसन्मस्तकायै नमो नमः। विकचाम्भोरुगदळलोचनायै नमो नमः। शरश्चाम्पेयपुष्पाभनासिकायै नमो नमः। लसत्कनकताटङ्कयुगळायै नमो नमः। मणिधर्पणशङ्काशकपोलायै नमो नमः। ताम्बूलपूरितस्मेरवदनायै नमो नमः। सुपक्वदाडिमी बीजरदनायै नमो नमः। कम्बुभोगसमश्छाय कन्धरायै नमो नमः। स्थूलमुक्तापलोधार सुहारायै नमो नमः। गिरीशबद्धमाङ्गल्यमङ्गलायै नमो नमः। पद्मपाशाङ्कुशलसत्कराब्जायै नमो नमः। पद्मकैरवमन्दारसुमालिन्यै नमो नमः। स्वर्णकुम्भयुग्माभसुकुचायै नमो नमः। रमणीयचतुर्बाहुसंयुक्तायै नमो नमः। कनकाङ्गदकेयूरभूषितायै नमो नमः। बृहत्सौवर्णसौन्दर्यवसनायै नमो नमः। बृहन्नितम्बविलसज्जगनायै नमो नमः। सौभाग्यजातशृङ्गारमध्यमायै नमो नमः। दिव्यभूषणसन्दोगरञ्जितायै नमो नमः। पारिजातगुणाधिक्यपदाब्जायै नमो नमः। सुपद्मरागशङ्काशचरणायै नमो नमः। श्रीकामकोटि महापद्मपीठस्थायै नमो नमः। श्रीकण्ठनेत्रकुमुदचन्द्रिकायै नमो नमः। शशामररमावाणी वीजितायै नमो नमः। भक्तरक्षणदाक्षिण्यकटाक्षायै नमो नमः। भूतेशालिङ्गनोद्भूत पुलकाङ्ख्यै नमो नमः। अनङ्गजनकापाङ्ग वीक्षणायै नमो नमः। ब्रह्मोपेन्द्रशिरोरत्नरञ्जितायै नमो नमः। शशिमुख्यमरावधू सेवितायै नमो नमः। लीलाकल्पितब्रह्माण्डमण्डलायै नमो नमः। अमृतादिमहाशक्तिसमृतायै नमो नमः। एकातपत्रसाम्राज्यधायिकायै नमो नमः। सनकादिसमाराध्य पादुकायै नमो नमः। देवर्षिभिः स्तूयमान वैभवायै नमो नमः। कलशोद्भव दूर्वास पूजितायै नमो नमः। मत्वेव वक्त्र षड्वक्त्रवत्सलायै नमो नमः। चक्रराजमहामयन्त्रमध्यवर्त्यै नमो नमः। चितग्निकुण्डसम्भूतसुदेहायै नमो नमः। शशाङ्ककण्ठसंयुक्तमुकुटायै नमो नमः। मत्तहंसवधूमन्दगमनायै नमो नमः। वन्दारुजनसन्दोहवन्दितायै नमो नमः। अन्तर्मुखजनानन्दफलदायै नमो नमः। पतिव्रताङ्गनाभीष्टफलदायै नमो नमः। अव्याजकरुणापूरपूरितायै नमो नमः। निरञ्जनचिदानन्दसंयुक्तायै नमो नमः। सहस्रसूर्यसंयुक्तप्रकाशायै नमो नमः। रत्नचिन्तामणिगृहमध्यस्थायै नमो नमः। हानिवृद्धिगुणाधिक्यरहितायै नमो नमः। महापद्माडवीमध्यनिवासायै नमो नमः। जाग्रत्स्वप्नसुषुप्तीनां साक्षिभुक्त्यै नमो नमः। महापापौघपापानां विनाशिन्यै नमो नमः। दुष्टभीतिमहाभीतिभञ्जनायै नमो नमः। समस्तदेवतनुजप्रेरकायै नमो नमः। समस्तहृदयाम्बोज निलयायै नमो नमः। अनाहतमहापद्ममन्दिरायै नमो नमः। सहस्रारसरोजातवासितायै नमो नमः। पुनरावृत्तिरहितपुरस्थायै नमो नमः। वाणी गायत्री सावित्री सन्नुतायै नमो नमः। नीलारमाभू सम्पूज्य पदाब्जायै नमो नमः। लोपामुद्रार्चित श्रीमच्छरणायै नमो नमः। सहस्ररति सौन्दर्य शरीरायै नमो नमः। भावनामात्रसन्तुष्टहृदयायै नमो नमः। गतसम्पूर्णविज्ञानसिद्धितायै नमो नमः। त्रिलोचनकृतोल्लासफलधायै नमो नमः। श्रीसुधाब्धिमणिद्वीपमध्यगायै नमो नमः। दक्षाद्वरविनिर्भेदसाधनायै नमो नमः। श्रीनाथसोदरीभूत शोभितायै नमो नमः। चन्द्रशेखरभक्तार्तिभञ्जनायै नमो नमः। सर्वोपाधिविनिर्मुक्तचैतन्यायै नमो नमः। नामपारायणाभीष्टफलदायै नमो नमः। सृष्टिस्थितिस्थिरोदानसङ्कल्पायै नमो नमः। श्रीषोडशाक्षरीमन्त्र मध्यगायै नमो नमः। अनाद्यन्तस्वयम्भूतदिव्यमूर्त्यै नमो नमः। भक्तहंसपरिमुख्यवियोगायै नमो नमः। मातृमण्डलसंयुक्तललितायै नमो नमः। बण्डदैत्यमहाशब्दनाशनायै नमो नमः। क्रूरबण्डशिरश्चेतनिपुणायै नमो नमः। दाद्रच्युतसुराधीश सुखदायै नमो नमः। चण्डमुण्डनिशुम्भादि खण्डनायै नमो नमः। रक्ताक्षरक्तजिह्वादि शिक्षणायै नमो नमः। महिषासुरदौर्वीर्य निग्रहायै नमो नमः। अभ्रकेशमहोत्साहकारणायै नमो नमः। महेशयुक्तनटनतत्परायै नमो नमः। निजभर्तृमुखाम्बोजचिन्तनायै नमो नमः। वृषभध्वजविज्ञानभावनायै नमो नमः। जन्ममृत्युजरारोगभञ्जनायै नमो नमः। विदेहमुक्तिविज्ञान सिद्धितायै नमो नमः। कामक्रोधादिषड्भक्त्रनाशनायै नमो नमः। श्रीराजराजार्चितपदसरोजायै नमो नमः। सर्ववेदान्तसिद्धान्त सुतत्वायै नमो नमः। श्रीवीरभक्तविज्ञाननिदानायै नमो नमः। अशेषदुष्टधनुजसूदनायै नमो नमः। साक्षात् श्री दक्षिणामूर्तिमनोज्ञायै नमो नमः। अयमेधाग्रसम्पूज्य महिमायै नमो नमः। दक्षप्रजापतिसुधावेषाढ्यायै नमो नमः। सुमबाणेक्षुकोदण्डमण्डितायै नमो नमः। नित्ययौवनमाङ्गल्यमङ्गलायै नमो नमः। महादेवसंयुक्त महादेव्यै नमो नमः। चतुर्विंशति तत्त्वैक स्वरूपायै नमो नमः। अधिमधुरचापहस्ताम् अपरिमितामोदबाणसौरभ्याम् अरुणामतिशयकरुणाम् अभिनवकुलसुन्दरी वन्दे। ॐ श्री गुरुभ्यो नमः। हरिः ॐ। सर्वेषां महाजनानां सहकुटुम्बानां क्षेमस्थैर्यवीर्यविजयायुरारोग्य ऐश्वर्याणामभिवृद्ध्यर्थम् अरोहदृढात्रदेहसिद्ध्यर्थम् सर्वाभीष्टसिद्ध्यर्थम् समस्तशत्रुबाधानिवारणार्थम् श्रीमहिषासुरमर्दिनी अष्टोत्तरशतनामावली पारायणम् अद्य करिष्ये। ध्यानम् अक्षस्रक्परशुं गतेषु कुलिशं पद्मं धनुकुण्डिकां दण्डं शक्तिमतिं च शर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शनेकददतीं हस्तैः प्रवालप्रभां सेवे शैरिवमर्दिनीं मिह महालक्ष्मीं सरोजस्थिताम्। ॐ महत्यै नमः। ॐ चेतनायै नमः। ॐ मायायै नमः। ॐ महागौर्यै नमः। ॐ महेश्वर्यै नमः। ॐ महोदरायै नमः। ॐ महाबुद्ध्यै नमः। ॐ महाकाल्यै नमः। ॐ महाबलायै नमः। ॐ महासुधायै नमः। ॐ महानिद्रायै नमः। ॐ महामुद्रायै नमः। ॐ महादयायै नमः। ॐ महालक्ष्म्यै नमः। ॐ महाभोगायै नमः। ॐ महामोहायै नमः। ॐ महाजयायै नमः। ॐ महातुष्ट्यै नमः। ॐ महालज्जायै नमः। ॐ महाधृत्यै नमः। ॐ महाघोरायै नमः। ॐ महादंष्ट्रायै नमः। ॐ महाकान्त्यै नमः। ॐ महास्मृत्यै नमः। ॐ महापद्मायै नमः। ॐ महामेधायै नमः। ॐ महाबोधायै नमः। ॐ महातपसे नमः। ॐ महासंस्थानायै नमः। ॐ महारवायै नमः। ॐ महारोषायै नमः। ॐ महायुधायै नमः। ॐ महाबन्धनसंहार्यै नमः। ॐ महाभयविनाशिन्यै नमः। ॐ महानेत्रायै नमः। ॐ महावक्त्रायै नमः। ॐ महावक्षसे नमः। ॐ महाभुजायै नमः। ॐ महीरुहायै नमः। ॐ पूर्णायै नमः। ॐ महाछायायै नमः। ॐ महानाधायै नमः। ॐ महाशान्त्यै नमः। ॐ महाश्वासायै नमः। ॐ महापर्वतनन्दिन्यै नमः। ॐ महाब्रह्ममय्यै नमः। ॐ मात्रे नमः। ॐ महासारायै नमः। ॐ महासुरज्ञै नमः। ॐ महत्यै नमः। ॐ पार्वत्यै नमः। ॐ चर्चितायै नमः। ॐ शिवायै नमः। ॐ महाक्षान्त्यै नमः। ॐ महाभ्रान्त्यै नमः। ॐ महामात्रायै नमः। ॐ महामय्यै नमः। ॐ महाकुलायै नमः। ॐ महालोलायै नमः। ॐ महामायायै नमः। ॐ महाफलायै नमः। ॐ महानीलायै नमः। ॐ महाशीलायै नमः। ॐ महाबलायै नमः। ॐ महाकालायै नमः। ॐ महाचित्रायै नमः। ॐ महाचेतवे नमः। ॐ महाहेतवे नमः। ॐ यशस्विन्यै नमः। ॐ महाविद्यायै नमः। ॐ महासाध्यायै नमः। ॐ महासत्यायै नमः। ॐ महागत्यै नमः। ॐ महासुखिन्यै नमः। ॐ महादुःस्वप्ननाशिन्यै नमः। ॐ महामोक्षप्रदायै नमः। ॐ महापक्षायै नमः। ॐ महायशस्विन्यै नमः। ॐ महाभद्रायै नमः। ॐ महावाण्यै नमः। ॐ महारोगविनाशिन्यै नमः। ॐ महाधारायै नमः। ॐ महाकारायै नमः। ॐ महामार्यै नमः। ॐ केचर्यै नमः। ॐ महाक्षेमङ्कर्यै नमः। ॐ महाक्षमायै नमः। ॐ महेश्वर्यप्रदायिन्यै नमः। ॐ महाविषज्ञे नमः। ॐ विषधायै नमः। ॐ महादुःखविनाशिन्यै नमः। ॐ महावर्षायै नमः। ॐ महातत्त्वायै नमः। ॐ महाकैलासवासिन्यै नमः। महासुभद्रायै नमः। ॐ महासुभगायै नमः। ॐ महाविद्यायै नमः। ॐ महासत्यै नमः। ॐ महाप्रत्यङ्गिरायै नमः। ॐ महानित्यायै नमः। ॐ महाप्रलयकारिण्यै नमः। ॐ महाशक्त्यै नमः। ॐ महामत्यै नमः। ॐ महामङ्गलकारिण्यै नमः। ॐ महादेव्यै नमः। ॐ महालक्ष्मी नमः। ॐ महामात्रे नमः। ॐ महापुत्रायै नमः। इति श्रीमहिषासुरमर्दिनी अष्टोत्तरशतनामावली सम्पूर्णम्। विद्युद्दामसमप्रभां मृगपतिस्कन्दस्थितां भीषणां कन्याभिकरवालकेटविलसद्हस्ताभिरासेवितां हस्तैश्चक्रतराळिकेटविशिखां चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ஓம் ஸ்ரீ சத்குருப்யோ நம. ஸ்ரீதேவி மகாத்மியம். பாராயணத்தில் நேற்றுடன் உத்திரபாகமானது நிறைவடைந்தது. பிறகு தேவி சண்டிகா பரமேஸ்வரியை வேதகோஷம் செய்து நமஸ்கரிக்க வேண்டும். அதன் தொடர்ச்சியாக இன்று துர்கா சூக்தம், அதனுடைய விளக்கம். ஓம். அக்னி வடிவில் விளங்கும் சக்திக்கு சோமரசத்தை பிழிந்து தருவோம். அனைத்தையும் அறியும் அந்த சக்தி எமது பகைமைகளை பொசுக்கட்டும். அது எமது எல்லா ஆபத்துக்களையும் போக்கட்டும். கப்பலால் கடலை கடப்பது போல் பாவக்கடலிலிருந்து அக்னி சக்தி நம்மை அக்கறை சேர்க்கட்டும். செந்நிற வண்ணத்தினாலும் தனது ஒளியால் பகைவர்களை எரிப்பவளும் ஞானக்கண்ணால் காணப்பட்டவளும் கருமபலனை கூட்டி வைப்பவளுமான துர்காதேவியை நான் சரணடைகின்றேன். பிறவிக் கடலை எளிதில் கடத்துவிப்பவளே, கடத்துவிக்கும் உனக்கு நமஸ்காரம். அக்னி சக்தியே, போற்றத்தக்க நீ எங்களை நல்ல உபாயங்களால் எல்லா ஆபத்துகளிலிருந்தும் கரையேற்றுவிக்க வேண்டும். எங்களுக்கும் வாசஸ்தலமும் விளைபூமியும் நிறைய கூட்டி வைக்க வேண்டும். எங்கள் புத்திரர்களுக்கும் பௌத்திரர்களுக்கும் நன்மை அளிக்க வேண்டும். ஆபத்தை போக்கும் அக்னி சக்தியே, கப்பலால் கடலை கடப்பது போல் எங்களை எல்லா பாவங்களினின்றும் கடத்தி வைப்பாய். அக்னி சக்தியே, அத்ரி மகரிஷியைப் போல் அனைவரும் இன்புறுமாறு மனதார அனுகிரகித்துக் கொண்டும் எங்களுடைய உடலை ரட்சித்துக் கொண்டும் இருக்க வேண்டும். எதிரிகளின் சேனைகளை வெல்லுவதும் அடக்குவதும் உக்கிரமானதுமான அக்னி சக்தியை பரமபதத்திலிருந்து அழைக்கின்றோம். அச்சக்தி எல்லா ஆபத்துக்களையும் போக்குவதாக. அக்னி தேவன் நமது பாவங்களை போக்கி குற்றங்களை மன்னிக்கட்டும். அக்னியே, யாகங்களில் போற்றப்பெறும் நீ இன்பத்தை வளர்க்கின்றாய். கருமபலனை அளிப்பதும் ஹோமத்தை செய்வதும் ஸ்தோத்திரம் செய்யப்படுவதும் நீயே ஆகின்றாய். அக்னி சக்தியே, உனது உடலையும் ஹவிசினால் இன்புறச் செய்து எங்களுக்கும் எல்லா சௌபாகியங்களையும் அருள்வாய். இந்திரனிடம் விளங்கும் சக்தியே, பாவத் தொடர்பின்றி பாவமான பொருளுடன் கூடி அமிர்தத்தால் அபிஷேகம் செய்யப்பட்டு எங்கும் பரவி நிற்கும் உன்னை சேவிக்கின்றேன். சொர்க்கத்தின் உச்சியில் வசிக்கும் தேவர்கள் விஷ்ணு பக்தனான என்னை இவ்வுலகில் இருக்கும் போதே பேரின்பத்திற்கு உரியவனாக்குதல் வேண்டும். கன்னியாகவும் குமரியாகவும் உள்ள தேவியை தியானிக்கின்றோம். பரமேஸ்வரனுக்காகவே தோன்றி பரமேஸ்வரனை அடைந்த அவளை வழிபடுகின்றோம். அந்த துர்காதேவி எங்கள் நல்வாழ்வில் நல்வழியில் செலுத்திக் கொண்டு ஆட்கொள்ள வேண்டும். இந்த துர்கா சூக்தத்தின் சாராம்சம் என்னவென்றால், அக்னியையும் இந்திரனையும் வேண்டுவதும் அவர்களுடைய சக்திக்கு அதிதேவதாய் விளங்கும் துர்க்கையை வேண்டுவதே ஆகும். அதன் பிறகு விஷ்ணுவிடம் பக்தி செய்வதும் தேவியிடம் பக்தி செய்வதும் ஒன்றே என்பது இந்த சூக்தத்தினால் பெறப்படுகிறது. இந்த மகத்துவமான மறைபொருளான வேதத்தின் சாராம்சமான துர்கா சூக்தத்தை தேவியை நோக்கி குறித்து வேதகோஷம் செய்வோம். அம்பாளுடைய அருளுக்கு பாத்திரமாக வேண்டிக்கிறேன். ராதே கிருஷ்ணா. ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। सर्वेषां जनानां सहकुटुम्बानां समस्तदुःखनिवारणार्थं, भीतिनिवारणार्थं, शत्रुबाधानिवारणार्थं दुर्गासूक्तपारायणम् अद्य करिष्ये। ध्यानम्। दुर्गे स्मृता हरसि भीतिम् अशेषजन्तोः स्वस्तैः स्मृतामतिमतीव शुभां दधासि। दारिद्र्यदुःखभयहारिणी का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। सर्वाबाधाः प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम्। ॐ जातवेधसे सुनवामसो ममराति यतो नितहाति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं। दुरितात्यग्निः। ताम् अग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मबलेषु जुष्टां दुर्गां देवीगुं शरणमगं प्रपद्ये। सुतरसितरसे नमः। अग्ने त्वं पारय नव्यो अस्मान् स्वस्तिभिरधि दुर्गाणि विश्वा ओश्च पृथ्वे बहुला नभुर्वी भवतोकाय तनया यशयोः। विश्वानिनो दुर्गः जातवेधस्सिन्धुं ननावा दुरितादिपर्षि। अग्ने अत्रिवन् मनसा गृणानोऽस्माकं बोध्यविद तनूनाम्। पृतनाजितगुं सहमान मुग्रमग्निगुं हुवेम परमात्सधस्तात्। स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अधिदुरितात्यग्निः। प्रत्नोषि कमीढ्यो अध्वरेषु सनात्सगोता नव्यत्ससत्से स्वाञ्चाग्ने तनुवं पिप्रय स्वास्मभ्यञ्च सौभगमायजस्वा। गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णो रनुसञ्चरेमाम्। नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ ह्रीं श्री महागौरी दुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अथ श्रीदुर्गासहस्रनामस्तोत्रम्। ॐ श्रीदुर्गायै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। शरणागतधीनार्थ परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणी नमोऽस्तु ते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्रागिनो देवी दुर्गे देवी नमोऽस्तु ते। ॐ श्रीनारद उवाच। कुमारगणगम्भीर देवसेनापथे प्रभो सर्वाभीष्टप्रदं पुंसां सर्वपापप्रणाशनम् गुह्याद्गुह्यतरं स्तोत्रं भक्तवर्धकमञ्जसां मङ्गलं ग्रहपीडादि शान्तिधं वक्तुमर्हसि। स्कन्द उवाच। शृणु नारद देवर्षे लोकानुग्रहकाम्यया यत्पृच्छसि परं पुण्यं तत्ते वक्ष्यामि कौतुकात्। माता मे लोकजननी हिमवन्नगसत्तमात् सेनायां ब्रह्मवादिन्यां प्रादुर्भूता हरप्रिया महता तपसाराध्य शङ्करं लोकशङ्करम् स्वमेव वल्लभं बेजे कलेव हि कलानिधिम्। नघानामधिराजस्तु हिमवान् विरहादुरः। स्वसुताया परीक्षेणे वसिष्ठेन प्रबोधितः। त्रिलोकजननी सेयम् प्रसन्ना त्वयि पुण्यतः। प्रादुर्भूता सुतात्वेन तद्धियोगम् शुभम् त्यज। बहुरूपा च दुर्घेयम् बहूनाम्नी सनातनी। सनातनस्य जाया सा पुत्री मोहम् त्यजाधुना। इति प्रबोधितः शैलत्ताम् तुष्टावः पराम् शिवाम्। तथा प्रसन्ना सा दुर्गा पितरम् प्राह नन्दिनी। मत्प्रसादात् परम् स्तोत्रम् हृदये प्रतिभासताम्। तेन नाम्नाम् सहस्रेण पूजयन् काममाप्नुहि। इत्युक्त्वान्तर्हतायाम् तु हृदये स्फुरितम् तथा नाम्नाम् सहस्रम् दुर्गायाः पृच्छते मे यदुक्तवान्। मङ्गलानाम् मङ्गलम् तद्दुर्गा नाम सहस्रकम्। सर्वाभीष्टप्रदाम् पुंसाम् ब्रवीम्यखिल कामदम्। दुर्गादेवी समाख्याता हिमवान् ऋषिरुच्यते। छन्दोऽनुष्टुप् जपो देव्या प्रीतये क्रियते सदा। अस्य श्रीदुर्गासहस्रनामस्तोत्रमहामन्त्रस्य हिमवान् ऋषिः, अनुष्टुप्छन्दः, दुर्गा भगवती देवता, श्रीदुर्गादेवी प्रसादसिद्ध्यर्थे सहस्रनाम जपे विनियोगः। ॐ श्रीभगवत्यै दुर्गाय नमः। अथ ध्यानम्। ॐ ह्रीं कालाभ्राभां कटाक्षैररिकुलभयतां मौलिबद्धेन्दुरेखाम् शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामैः। ॐ श्रीदुर्गायै नमः। ॐ शिवात्तोमा रमा शक्तिरनन्ता निष्कलामला शान्ता माहेश्वरी नित्या शाश्वता परमाक्षमा अचिन्त्या केवलानन्ता शिवात्मा परमात्मिका अनादिरव्यया शुद्धा सर्वज्ञा सर्वगाश्चला। एकानेकविभागस्था मायातीता सुनिर्मला महामाहेश्वरी सत्या महादेवी निरञ्जना काष्ठा सर्वन्तरस्थापि चित्तक्तिश्चात्रिलालिता सर्वा सर्वात्मिका विश्वा ज्योतिरूपाक्षरामृता शान्ता प्रतिष्ठा सर्वेषा निवृत्तिरमृतप्रधा व्योममूर्तिर्व्योमसंस्था व्योमधाराच्युतातुला अनाधिनिधनामोघा कारणात्मकलाकुला ऋतुप्रथमजानाभि अमृतात्मशमाश्रया प्राणेश्वरप्रिया नम्या महामहिषघातिनी प्राणेश्वरी प्राणरूपा प्रधानपुरुषेश्वरी सर्वशक्तिकलाकामा महिषेष्ठविनाशिनी सर्वकार्यनियन्त्री च सर्वभूतेश्वरेश्वरी अङ्गधादिधरा चैव तथा मुकुटधारिणी सनातनी महानन्दा आकाशयोनिस्तयेच्छ्यते चित्प्रकाशाश्वस्वरूपा च महायोगेश्वरेश्वरी महामाया चतुष्पारा मूलप्रकृतिरीशिका संसारयोनिः सकला सर्वशक्ति समुद्भवा संसारपारा दुर्वारा दुर्निरीक्षा दुरासदा प्राणशक्तिश्च सेव्या च योगिनी परमाकला महाविभूतिर्दुर्दर्शा मूलप्रकृतिसम्भवा अनाद्यनन्तविभवा। परार्ता पुरुषारणिः सर्गस्थित्यन्तकृच्छैव सुदुर्वाच्या दुरात्यया शब्दगम्या शब्दमाया शब्दाख्यानन्दविग्रहा प्रधानपुरुषातीता प्रधानपुरुषात्मिका पुराणी चिन्मया पुंसा इष्टदा पुष्टिरूपिणी भूतान्तरस्था कूटस्था महापुरुषसंज्ञिता जन्ममृत्युजरातीता सर्वशक्तिस्वरूपिणी वाञ्छाप्रधान्न विच्छिन्न प्रधानानुप्रवेशिनी क्षेत्रज्ञा चिन्त्यशक्तिस्थो प्रोच्यते व्यक्तलक्षणा मलापवर्जिता नादि माया हृदयतत्त्विका प्रीतिश्च प्रकृतिश्चैव महावासा ततोच्यते महामाया नगोत्पन्ना तामसी च ध्रुवा तथा व्यक्ता व्यक्तात्मिका कृष्णा रक्ता शुक्ला ह्यकारणा प्रोच्यते कार्यजननी नित्यप्रसवधर्मिणी सर्गप्रलय मुक्ता च सृष्टिस्थित्यन्तधर्मिणी ब्रह्मगर्भा चतुर्विंशस्वरूपा पद्मवासिनी अच्युदाह्लादिका विद्युत् ब्रह्मयोनिर्महालया महालक्ष्मी समुद्भावा भावितात्मा महेश्वरी महाभिमानमध्यस्था महानिद्रा सकौतुका सर्वार्थधारिणी सूक्ष्मा या विद्धा परमार्थधा अनन्तरूपा अनन्तार्था तथा पुरुषमोहिनी अनेकानेकहस्ता च कालत्रयविवर्जिता ब्रह्मजन्मा हरप्रीता मतिर्ब्रह्मा शिवात्मिका ब्रह्मेश विष्णुः सम्पूज्या ब्रह्माख्या ब्रह्मसञ्हिता व्यक्ता प्रथमजा ब्राह्मी महारात्रिः प्रकीर्तिता ज्ञानस्वरूपा वैराग्यरूपा ऐश्वर्यरूपिणी धर्मार्तिका ब्रह्ममूर्तिः प्रतिश्रुत कुमार्तिका अपां योनिः स्वयम्भूता मानसी तत्त्वसम्भवा ईश्वरस्य प्रिया प्रोक्ता शङ्करार्धशरीरिणी भवानी चैव रुद्राणि महालक्ष्मीस्तथाम्बिका माहेश्वरः समुत्पन्ना भुक्तिमुक्तिप्रदायिनी सर्वेश्वरी सर्ववन्द्या नित्यमुक्ता सुमानसा माहेन्द्रोपेन्द्रनमिता शङ्करीशानुवर्तिनी ईश्वरार्धसनगता माहेश्वरः पतिव्रता संसारशोषिणी चैव पार्वती हिमभत्सुता परमानन्ददात्री च गुणाग्रया योगता तथा ज्ञानमूर्तिश्च सावित्री लक्ष्मी श्रीकमला तथा अनन्तगुणगम्भीरा ह्यूरोनिलमणिप्रभा सरोजनिलया गङ्गा योगिध्येया सुरार्धिनी सरस्वती सर्वविद्या जगज्ज्येष्ठा सुमङ्गला वाग्देवी वरदावर्या कीर्तिः सर्वार्थसाधिका वागीश्वरी ब्रह्मविद्या महाविद्या सुशोभना ग्राह्यविद्या वेदविद्या धर्मविद्यात्मभाविता स्वाहा विश्वम्भरा सिद्धिः साध्या मेधा धृतिकृतिः सुनीतिः सङ्कृतिश्चैव। कीर्तिता नरवाहिनी पूजा विभाविनी सौम्या योग्यभाग्योगधायिनी शोभावती शाङ्करी च लोलामाला विभूषिता परमेष्टिप्रिया चैव त्रिलोकी सुन्दरी माता। नन्दा सन्ध्या कामधात्री महादेवी सुसात्विका महामगिषदर्पग्नी पद्ममालागहारिणी विचित्रमुकुटा रामा कामधाता प्रकीर्तिता पीताम्बरधरा दिव्या विभूषणविभूषिता दिव्याख्यसोमवधना जगत्संसृष्टिवर्जिता निर्यन्त्रा यन्त्रवाघस्था नन्दिनी रुद्रकालिका आदित्यवर्णा कौमारी मयूरवरवाहिनी पद्मासनगता गौरी महाकाली सुरार्चिता। अदितिर्नियता रौद्री पद्मगर्भा विवाहना विरूपाक्षा केशिवाः गुहापुरनिवासिनी महाफलानवध्याङ्गी कामरूपा सरिद्वरा भास्वद्रूपा भक्तिधात्री प्रणतक्लेशभञ्जना कौशिकी घोमिनी रात्रि त्रिदशारि विनाशिनी बहुरूपा सुरूपा च विरूपा रूपवर्जिता भक्तार्तिशमना भव्या भवभावविनाशिनी सर्वज्ञानपरीताङ्गी सर्वासुरविमर्दिका पिकस्विनी सामगीता भवाङ्घनिलया प्रिया दीक्षा विद्याधरी दीप्ता माहेन्द्राहितपादिनी सर्वदेवमया दक्षा समुद्रान्तरवासिनी अखलन्ता निराधारा नित्यसिद्धा निरामया कामधेनुर्बृहद्गर्भा धीमती मौननाशिनी निःसङ्कल्पा निरातङ्का विनया विनयप्रधा ज्वालामाला सहस्राढ्या देवदेवी मनोमया सुभग्गा सुविशुद्धा च वसुधेव समुद्भवा माहेन्द्रोपेन्द्रभगिनी भक्तिगम्या परावरा ज्ञानज्ञेया परातीता वेदान्तविषयामतिः दक्षिणा दाहिका दह्या सर्वभूतहृदि स्थिता योगमाया विभागज्ञा महामोहा गरीयसी। सन्ध्या सर्वसमुद्भूता ब्रह्मवृक्षाश्रियाधिभिः बीजाङ्कुरसमुद्भूता महाशक्तिर्महामतिः ख्यातिः प्रज्ञावती संज्ञा महाभोगीन्द्रशायिनी ह्रीङ्कृतिः शाङ्करी शान्ति गन्धर्वगणसेविता वैश्वानरी महाशूला देवसेना भवप्रिया महारात्री परानन्दा शची दुःस्वप्ननाशिनी ईड्या जया जगद्धात्री दुर्विज्ञेया सुरूपिणी गुहाम्बिका गणोत्पन्ना महापीठा मरुत्सुता हव्यवाहा भवानन्दा जगद्योनिः प्रकीर्तिता जगन्माता जगन्मृत्योर्जरातीता च बुद्धिता सिद्धिधात्री रत्नगर्भा रत्नगर्भाश्रया परा दैत्यहन्त्री श्रेष्ठदात्री मङ्गलैक सुविग्रहा पुरुषान्तर्गता चैव समाधिस्था तपस्विनी दिवि स्थिता त्रिनेत्रा च सर्वेन्द्रिया मना धृतिः सर्वभूताकृतिस्था च। तथा संसारतारिणी वेद्या ब्रह्मविवेद्या च महालीला प्रकीर्तिता। ब्रह्माणि बृहति ब्राह्मे ब्रह्मभूतागहारिणी हिरण्मयी महाधात्री संसारपरिवर्तिका। सुमालिनी सुरूपा च भास्विनी धारिणी तथा उन्मूलिनी सर्वसभा सर्वप्रत्ययसाक्षिणी। सुसौम्या चन्द्रवदना ताण्डवा शक्तमानसा सत्त्वशुद्धिकरी शुद्धा मलत्रयविनाशिनी। जगत्त्रयी जगन्मूर्तिर्त्रिमूर्तिरमृताश्रया विमानस्था विशोका च शोकनाशिन्यनाहता। हेमकुण्डलिनी काली पद्मवासा सनातनी सदा कीर्तिः सर्वभूतशया देवी सतां प्रिया। ब्रह्ममूर्तिर्कला चैव कृत्तिका खञ्जमालिनी व्योमकेशा क्रियाशक्तिर्इच्छाशक्तिः परागतिः। क्षोभिका कण्डिका भेद्या भेदाभेदविवर्जिता अभिन्ना भिन्नसंस्थाना वशिनी वंशधारिणी। गुह्यशक्तिर्गुह्यतत्त्वा सर्वदा सर्वतोमुखी भगिनी च निराधारा निराहारा प्रकीर्तिता। निरङ्कुशपदोद्भूता चक्रहस्ता विशोधिका श्रग्विणी पद्मसम्भेदकारिणी परिकीर्तिता। परावरविदानज्ञा महापुरुषपूर्वजा परावरज्ञा विद्या च विद्युज्जिह्वा जिताश्रया। विद्यामयी सहस्राक्षी सहस्रवदनात्मजा सहस्रश्मी सत्त्वस्था महेश्वरपदाश्रया। ज्वालिनी सन्मया व्याप्ता चिन्मया पद्मभेदिका महाश्रया महामन्त्रा महादेव मनोरमा। व्योमलक्ष्मी सिंहरता चेकितानामितप्रभा विश्वेश्वरी भगवती सकला कालहारिणी। सर्ववेद्या सर्वभद्रा गुह्या गूढा गुहारिणी प्रलया योगदात्री च गङ्गा विश्वेश्वरी तथा। कामदा कनका कान्ता कञ्चगर्भप्रभा तथा पुण्यदा कालकेशा च भोक्त्री पुष्करिणी तथा। सुरेश्वरी भूतिधात्री भूतिभूषा प्रकीर्तिता पञ्चब्रह्मः समुत्पन्ना परमार्थार्थविग्रहा। वर्णोदया भानुमूर्तेर्वाग्विज्ञेया मनोजवा मनोहरा महोरस्का तामसी वेदरूपिणी। वेदशक्तिर्वेदमादा वेदविद्या प्रकाशिनी योगेश्वरेश्वरी माया महाशक्तिर्महामयी। विश्वान्तस्था वियन्मूर्तिर्भार्गवी सुरसुन्दरी सुरभिर्नन्दिनी विद्या नन्दगोपतनूद्भवा। भारती परमानन्दा परावरविभोदिका सर्वप्रहरणोपेता काम्या कामेश्वरेश्वरी। अनन्तानन्दविभवा हृल्लेखा कनकप्रभा कूष्माण्डा धनरत्नाढ्या सुगन्धा गन्धधायिनी। त्रिविक्रमपदोद्भूता चतुरास्या शिवोदया सुदुर्लभा धनाध्यक्षा धन्या पिङ्गळलोचना। शान्ता प्रभास्वरूपा च पङ्कजायतलोचना इन्द्राक्षे हृदयान्तस्था शिवा माता च सत्क्रिया। गिरिजा च सुगुडा च नित्यपुष्टा निरन्तरा। दुर्गा कात्यायनी चण्डी चन्द्रिका कान्तविग्रहा। हिरण्यवर्णा जगदी जगद्यन्त्रप्रवर्तिका मन्दराद्री निवासा च सारधा स्वर्णमालिनी। रत्नमाला रत्नगर्भा व्युष्टिर्विश्वप्रमाथिनी। पद्मानन्दा पद्मनिभा नित्यपुष्टा कृतोद्भवा। नारायणी दुष्टशिक्षा सूर्यमाता वृषप्रिया महेन्द्रभगिनी सत्या सत्यभाषा सुकोमला। वामा च पञ्चतपसां वरधात्री प्रकीर्तिता वाच्या वर्णेश्वरी विद्या दुर्जया दुरधिक्रमा। कालरात्रेर्महावेगा वीरभद्रप्रियाहिता भद्रकाली जगन्माता भक्तानां भद्रधायिनी। कराळा पिङ्गळाकारा कामभेत्री महामनाः यशस्विनी यशोदा च षडध्वपरिवर्तिका। शङ्किनी पद्मिनी शङ्क्या साङ्ख्ययोगप्रवर्तिका चैत्रादिवत्सरारूढा जगत्सम्पूरणीन्द्रजा। शुम्भग्नी केचराराध्या कम्बुग्रीवा बलीडिता खगारूढा महेश्वर्या सुपद्मनिलया तथा। विरक्ता गरुडस्था च जगती हृद्गुहाश्रया शुम्भादिमतना भक्त हृद्गह्वरनिवासिनी। जगत्त्रयारणी सिद्धसङ्कल्पा कामधा तथा सर्वविज्ञानदात्री च अनल्पकल्मषहारिणी। सकलोपनिषद्गम्या दुष्टदुष्प्रेक्ष्य सत्तमा सद्वृत्ता लोकसंव्याप्ता तुष्टिः पुष्टिक्रियावती। विश्वामरेश्वरी चैव भुक्तिमुक्तिप्रदायिनी शिवा धृता लोहिताक्षी सर्पमाला विभूषणा। निरानन्दा त्रिशूलासी धनुर्बाणादिधारिणी अशेषध्येयमूर्तिश्च देवानां च देवता। वराम्बिका गिरेः पुत्री निशुम्भविनिपादिनी सुवर्णा सुवर्णलसिता अनन्तवर्णा सदा धृता। शाङ्करी शान्तहृदया अहोरात्र विधायिका विश्वगोत्री गूढरूपा गुणपूर्णा च गार्ग्यजा। गौरी शाकम्भरी सत्यसन्धा सन्ध्यात्रयी धृता सर्वपापविनिर्मुक्ता सर्वबन्धविवर्जिता। साङ्ख्ययोगसमाख्याता अप्रमेया मुनीडिता विशुद्धशुकुलोद्भूता बिन्दुनाद समादृता। शम्भुवामाङ्कगा चैव शशितुल्यनिभानना वनमाला विराजन्ती अनन्तशयनाधृता। नरनारायणोद्भूता नारसिंही प्रकीर्तिता दैत्यप्रमाथिनी शङ्खचक्र पद्मगदाधरा। सङ्कर्षणसमुत्पन्ना अम्बिका सञ्जनाश्रया सुहृता सुन्दरी चैव धर्मकामार्थदायिनी। मोक्षदा मुक्तिनिलया पुराणपुरुषादृता महाविभूतिधाराद्या सरोजनिलया समा। अष्टादशभुजा अनादिर्नीलोत्पलदलाक्षिणी सर्वशक्ति समारूढा धर्माधर्म विवर्जिता। वैराग्यज्ञाननिरता निरालोका निरीन्द्रिया विचित्रगहनाधारा शाश्वतस्थानवासिनी। ज्ञानेश्वरी पीठचेला वेदवेदाङ्गपारगा मनस्विनी मन्युमाता महामन्यु समुद्भवा। अमन्युरमृतास्वादा पुरन्धरपरिष्टुता अशोच्या भिन्नविषया हिरण्यरजतप्रिया हिरण्यजननी भीमा हेमाभरणभूषिता विभ्राजमाना दुर्जेया ज्योतिष्टोमफलप्रदा। महानिद्रा समुत्पत्तिरनिद्रा सत्यदेवता दीर्घा ककुज्झिनी पिङ्गचटाधारा मनोज्ञदीः महाश्रया रमोत्पन्ना तमः पारे प्रतिष्ठिता त्रितत्त्वमाता त्रिविधा सुसूक्ष्मा पद्मसंश्रया। शान्त्यतीत कलातीत विखारा श्वेतचेलिका चित्रमाया शिवज्ञानस्वरूपा दैत्यमाधिनी काश्यपी कालसर्पभवेणिका शास्त्रमोनिका त्रिमूर्तिक्रियामूर्तिश्चतुर्वर्गचदर्शिनी। नारायणी नरोत्पन्ना कौमुदी कान्तिधारिणी कौशिकी ललिता लीला परावरविभाविनी वरेण्या अद्भुतमाहात्म्या वडवा वामलोचना सुभद्रा चेतनाराध्या शान्तिदा शान्तिवर्धिनी। जयादिशक्तिजननी शक्तिचक्रप्रवर्तिका त्रिशक्तिजननी जन्या षट्सूत्रपरिवर्णिता सुधौतकर्मणाराध्या युगान्तदहनात्मिका शङ्कर्षिणी जगद्धात्री कामयोनिः किरीटिनी। ऐन्द्री त्रैलोक्यनमिता वैष्णवी परमेश्वरी प्रद्युम्नजननी बिम्बः समोष्टे पद्मलोचना मदोत्कटा हंसगतिः प्रचण्डा चण्डविक्रमा वृषाधीशा परात्मा च विन्ध्या पर्वतवासिनी। हिमवन्मेरुनिलया कैलासपुरवासिनी चाणूरहन्त्री नीतिज्ञा कामरूपा त्रियीतनुः व्रतस्नाता धर्मशीला सिंहासननिवासिनी वीरभद्रा धृता वीरा महाकालसमुद्भवा। विद्याधरार्चिता सिद्धसाध्याराधितपादुका श्रद्धात्मिका पावनी च मोहिनी अचलात्मिका महाद्भुता वारिजाक्षी सिंहवाहनगामिनी मनीषिणी सुधावाणी वीणावादनतत्परा। श्वेतवाहननिषेव्या च लसन्मतिररुन्धती हिरण्याक्षी तथा चैव महानन्दप्रदायिनी वसुप्रभा सुमाल्याप्तकन्धरा पङ्कजानना परावरा वरारोहा सहस्रनयनार्चिता। श्रीरूपा श्रीमती श्रेष्ठा शिवनाम्नी शिवप्रिया श्रीप्रदा श्रुतकल्याणा श्रीधरार्धशरीरिणी श्रीकलानन्तदृष्टिश्च चक्षुद्रारातिसूधनी रक्तबीजनिहन्त्री च दैत्यसङ्घविमर्दिनी। सिंहारूढा सिंहिकास्या दैत्यशोणितपायिनी सुकीर्ति सहिता छिन्नसंशया रसवेधिनी गुणाभिरामा नाघारिवाहना निर्झराक्षिता नित्योदिता स्वयं ज्योतिः स्वर्णकाया प्रकीर्तिता। वज्रदण्डाङ्किताश्चैव तथा मृतसञ्जीविनी वज्रच्छन्ना देवदेवी वरवज्रस्वविग्रहा माङ्गल्या मङ्गलात्मा च मालिनी माल्यधारिणी गन्धर्वी तरुणी चान्द्रे खड्गायुधधरा तथा। सौदामिनी प्रजानन्दा ततः प्रोक्ता भृगुद्भवा एकानङ्गा च शास्त्रार्थ कुशला धर्मचारिणी। धर्मसर्वस्वाहा च धर्माधर्मविनिश्चया धर्मशक्तिर्धर्ममाया धर्मकानां शिवप्रदा। विधर्मा विश्वधर्मज्ञा धर्मान्तान्तरविग्रहा धर्मवर्ष्मा धर्मपूर्वा धर्मपराङ्गतान्तरा धर्मोपदेष्ट्री धर्मात्मा धर्मगम्या धराधरा कपालिनी शाकलिनी कलाकलितविग्रहा सर्वशक्ति विमुक्ता च कर्णिकारधराक्षरा कंसप्राणहरा चैव युगधर्मधरा तथा युगप्रवर्तिका प्रोक्ता त्रिसन्ध्या ध्येयविग्रहा स्वर्गापवर्गधात्री च तथा प्रत्यक्षदेवता। आदित्या दिव्यगन्धा च दिवाकरनिभप्रभा पद्मासनगता प्रोक्ता खड्गबाणशराशना शिष्टा विशिष्टा शिष्टेष्टा शिष्टश्रेष्ठप्रपूजिता शतरूपा शतावर्ता वितता रासमोदिनी। सूर्येन्दुनेत्रा प्रद्युम्नजननी सुष्ठमायिनी सूर्यान्तरस्थिता चैव सत्प्रतिष्ठितविग्रहा निवृत्ता प्रोच्यते ज्ञानपारघा सर्वतात्मजा कात्यायिनी चण्डिका च चण्डी हैमवती तथा दाक्षायणी सती चैव भवानी सर्वमङ्गला धूम्रलोचनहन्त्री च चण्डमुण्डविनाशिनी योगनिद्रा योगभद्रा समुद्रतनया तथा देवप्रियङ्करी शुद्धा भक्तभक्तिप्रवर्धिनी। त्रिनेत्रा चन्द्रमुकुटा प्रमतार्चितपादुका अर्जुनाभीष्टधात्री च पाण्डवप्रियकारिणी कुमारललनासक्ता हरबाहुः प्रधानिका विघ्नेशजननी भक्तविघ्नस्तोमप्रहारिणी। सुष्मितेन्दुमुखी नम्या जया प्रियसखी तथा अनादिनिधना प्रेष्टा चित्रमाल्यानुलेपना कोटिचन्द्रप्रतीकाशा कूठजालप्रमादिनी कृत्या प्रहारिणी चैव मारणोच्चाटनी तथा सुरासुरप्रवध्याङ्घ्रिर्मोहग्नि ज्ञानधायिनी षड्वैरी निग्रहगदी वैरिविद्राविणी तथा भूतसेव्या भूतधाद्री भूतपीठा विमर्दिका नारदस्तुतचारित्रा वरदेशा वरप्रधा। वामदेवस्तुता चैव कामधा सोमशेखरा दिग्बालसेविता भव्या भामिनी भवदायिनी स्त्रीसौभाग्यप्रदात्री च भोगदा रोगनाशिनी व्योमगा भूमिगा चैव मुनिपूज्यपदाम्बुजा वनदुर्गा च दुर्बोधा महादुर्गा प्रकीर्तिता। अत फलश्रुतिः। इतीदं कीर्तिदं भद्रदुर्गा नाम सहस्रकम् त्रिसन्ध्यं यः पठेन्नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। ग्रहभूतपिशाचादिपीडा नश्यत्यसंशयम् बालग्रहादिपीडायाः शान्तिर्भवति कीर्तनात्। मारिकादि महारोगे पठतां सौख्यदं नृणाम् व्यवहारे च जयदं शत्रुबाधानिवारकम्। दम्पत्योः कलहे प्राप्ते मितः प्रेमाभिवर्धकम्। आयुरारोग्यदं पुंसां सर्वसम्पत्प्रदायकम्। विद्याभिवर्धकं नित्यं पठताम् अर्थसाधकम्। सुभदं शुभकार्येषु पठतां शृणुतामपि। यः पूजयति दुर्गां तां दुर्गा नाम सहस्रकैः। पुष्पैः कुङ्कुमसम्मिश्रैः स तु यत्काङ्क्षते हृदि। तत्सर्वं समवाप्नोति नास्ति नास्त्यत्र संशयः। यन्मुखे ध्रियते नित्यं दुर्गा नाम सहस्रकम्। किं तस्येतरमन्त्रौघैः कार्यं धन्यतमस्य हि। दुर्गा नाम सहस्रस्य पुस्तकं यद्गृहे भवेत्। न तत्र ग्रहभूतादिबाधा स्यान्मङ्गलास्पदे। तद्गृहं पुण्यदं क्षेत्रं देवी सान्निध्यकारकम्। एतस्य स्तोत्रमुख्यस्य पाठकः श्रेष्ठमन्त्रवित्। देवतायाः प्रसादेन सर्वपूज्यः सुखी भवेत्। इत्येतन्नगराजेन कीर्तितं मुनिसत्तमा। गुह्यात् गुह्यधरं स्तोत्रं त्वयि स्नेहात् प्रकीर्तितम्। भक्ताय श्रद्दधानाय केवलं कीर्त्यतामिदम्। हृदि धारय नित्यं त्वं देव्यनुग्रहसाधकम्। ॐ विद्युद्दामसमप्रभां मृगपतिस्कन्दस्थितां भीषणां कन्याभिः करवालकेटविलसत्हस्ताभिरासेविताम् हस्तैश्चक्रतराळिकेटविशिखां छापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। लं पृथिव्यात्मिकायै गन्धं समर्पयामि। हं आकाशात्मिकायै पुष्पाणि समर्पयामि। यं वायवात्मिकायै धूपमघ्रापयामि। रं अग्न्यात्मिकायै दीपं दर्शयामि। वं अमृतात्मिकायै अमृतं महानैवेद्यं नैवेदयामि। संसर्वात्मिकायै ताम्बूलादि सर्वोपचारान् समर्पयामि। इति श्रीस्कान्दपुराणे स्कन्धनारदसंवादे दुर्गासहस्रनामस्तोत्रं सम्पूर्णम्। ॐ तत्सत्।